श्रीमद्रामायणी अरण्यकाण्डे पञ्चमसर्गः हत्वा तु तं भीमबलं विराधं राक्षसं वने ततः सीतां परिष्वच्य समस्वास्य च वीर्यवान् अप्रवीत् भ्रातरं रामो लक्ष्मणं दीप्ततेजसं कष्टं वनमिदं दुर्गं न च स्मो वनगोचराः अभिगच्छामहे शीघ्रं शरभङ्गं तपोधनम् आश्रमं शरभङ्गस्य राघवोऽभिजगामः तस्य देवप्रभावस्य तपसा भावितात्मनः समीपे शरभङ्गस्य ददर्श महादद्भुतं विप्राजमानं वपुषा सूर्यवैश्वानरप्रभम् रथप्रवरमारूढमाकाशे विबुधानुगम् असंस्पृशन्तं वसुधां ददर्श विभुधीश्वरं सम्प्रभाभरणं देवं विरजोम्भरदारिणं तत्विधै देव बहुभिः पूज्यमानं महात्मभिः हरितैर्वाजिभिर्युक्तमन्तरिक्षगतं रथम् ददर्शादूरतस्तस्य तरुणादित्यसंनिभम् पाण्डुराभ्रघनप्रज्ञं चन्द्रमण्डलसंनिभम् अपश्यद्विमलं चत्रं चित्रमाल्योपशोभितं चामरव्यजनी चाग्री रुक्मदण्डी महाधनी गृहीते वरनारीभ्यां तूयमाने च मूर्धनी गन्धर्वामरसिद्धाश्च भगवत्परमर्षयः अन्तरिक्षगतं देवं गीर्भिरग्न्याभिरैडयन् सकसम्भाषमाणी तु शरभङ्गेन वासवे दृष्ट्वा शतक्रतुं तत्र रामो लक्ष्मणमब्रवीतु रामोदरतमुद्दिश्य भ्रातुर्दर्शयताद्भुतम् अर्चिष्मन्तं श्रिया जुष्टमद्भुतं पश्य लक्ष्मण प्रतपन्तमिवादित्यमन्तरिक्षगतं रथं योहयाः पुरुहूतस्य पुरा शक्रस्य न श्रुताः अन्तरिक्षगता दिव्यास्त इमे हरयो द्रुमम् इमे च पुरुषव्याक्रये तिष्ठन्त्यभितो दिशम् शतं शतं कुण्डलिनो युवानः कपाणयः विस्तीर्णविपुलोरस्काः परिघायत बाघवः शूणां सुवसनाः सर्वे व्याघ्रा इव दुरा सदाः गुरुदेशेषु सर्वेषां काराज्वलनसन्निभाः रूपं बिभ्रति सौमित्री पञ्चविंशतिवार्षिकम् एतत्ति किल देवानां वयो भवति नित्यदा यदि मे पुरुषव्याघ्रा दृश्यन्ति प्रियदर्शनाः इहैव सह वैदेह्या मुहूर्तं तिष्ठलक्ष्मण यावज्जानां यकं व्यक्तं कयेषद्युतिमान् रथी तमेव मुक्त्वा सौमित्रिमिहैव स्थीयतामिति अभिचक्रामकाकुत्सशरभङ्गाश्रमं प्रति ततस्तमभिगम्यन्तं प्रेक्ष रामं सचीपतिः शरभङ्गमनुज्ञाप्य विभुदानिदमब्रवीत् इहोपयात्य संरामो यावन्मां नाभिभाषते निष्ठां नयत तावत्तु ततो मा द्रष्टुमर्हति जितवन्तं कृतार्थं हि तदाकमचिरादिमं कर्म ह्यनेन कर्तव्यं महादैन्यैः सुदुष्करम् अथ वज्रीतं तमामन्त्र्यमानयित्वा च तापसं रथेन हययुक्तेन ययौ दिवमरिन्दमः प्रयाति तु सहस्राक्षी राघवः सपरिश्चतः अग्निहोत्रमुपासीनं शरभङ्गमुपागमतु तस्य पादौ च सङ्गृह्य रामः सीता च लक्ष्मणः
निषेधुस्तदनुज्ञाता लब्धवासा निमन्त्रिताः ततस्य कृपयानं तु पर्यपृश्चत राघवः शरभङ्गश्च तत्सर्वं राघवायन्यवेदयतु वामीशवरदो रामप्रमुखलोकं निनीशति जितमुग्रेण तपसा दुष्प्रापमकृतात्मभिः अहं ज्ञात्वा नरव्याघ्रवर्तमानमदूरतः ब्रह्मलोकं न गच्छामि त्वामदृष्ट्वा प्रियातिथिं त्वयाहं पुरुषव्याघ्र धार्मिकेण महात्मना समागम्य गमिष्यामि त्रिदिवं चावरं परम् अक्षया नरसार्दूलजिता लोका मया सुभाः ब्राह्म्याश्च नाकपृष्ठाश्च प्रतिगृह्णीष्व मामकाम् एवमुक्तो नरव्याघ्र सर्वशास्त्रविशारदः ऋषिणा शरभङ्गेन राघवो वाक्यमब्रवीतु अहमेवाकरिष्यामि सर्वान् लोकान् महामुनि आवासं त्वहमिष्यामि प्रदिष्टमिह कानने राघवेनैव मुक्तस्तु शक्रतुल्यबलेन वै शरभङ्गो महाप्राज्ञः पुनरेवाब्रवीत्वचः इह राम महातेजः सुतीक्ष्णो नाम धार्मिकः वसत्यरङ्गे नियतः सति श्रेयो विधास्यति सुतीक्ष्णमभिगच्छ त्वं शुचौ देशे तपस्विनं रमणीयो वनोद्देशे सति वासं विधास्यति इमं मन्दाकिनीं राम प्रतिश्रोतमनुव्रज नदीं पुष्पोडुप वकं ततस्तत्र गमिष्यसि येष पन्थानरव्याघ्रमुहूर्तं पश्यता तमां यावच्चाहामि गात्राणि जीर्णं त्वचमिघोरगः ततोऽग्निं ससमाधाय कृत्वा चाचेन मन्त्रवतु शरभङ्गो महातेजः प्रविवेशकुतासनम् तस्य रोमाणि केशांश्च तदा वह्निर्महात्मनः जीर्णं त्वचं तदस्तीनि यश्च मांसं च शोणितं स च पावकसङ्कासः कुमारः समपत्यताम् वृत्तायाग्निचया तस्माश्चरभङ्गो व्यरोचताम् स लोकानाहिताग्नीनां ऋषीणां च महात्मनां देवानां च व्यतिक्रम्य ब्रह्मलोकं व्यरोहताम् स पुण्यकर्मा भुवने द्विजगर्षभः पितामहं सानुचरं ददर्शः पितामहश्चापि समीक्षतं द्विजं ननन्दसुस्वागतमित्युवाचः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे पञ्चमः सर्गः।